श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टूपछन्दः सीताशक्तिः श्रीमद् हनुमानकीलकं श्रीसीतारामचन्द्रपित्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुषं बधपद्मासनस्तं पीतं वासोऽवसानं नवकमलदलस्पर्दिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटा मण्डनं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकम् अक्षरं पूसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूनधनुर्बाणं पाणिं नक्तं चरान्तकम् स्वलीलया जगत्रातुम्, आविर्भूतम् अजं विभुं रामरक्षां पठेत् प्राज्ञ पापग्निं सर्वकामदं मे राघव पातु भालं दशरथात्मजः कौशल्येयोदृशः पातु विश्वामित्रप्रियश्रुति घ्राणं पातुमखत्राता मुखं सौमित्रिवत्सलः जिह्वाविद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करोसीतापति पातु हृदयं जामदग्नजेत् मध्यं पातु खरध्वंसी नाम्भीं जाम्बवदाश्रयः सुग्रीवेशक्कटिपातु शक्तिनि हनुमत्प्रभु उरुरघुत्तमः पातु रक्षकुलविनाशकृत् जानुनीसेतुकृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रीधा पातु रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृतिपठेत् सच्चिरायुसुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिणच्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं राम रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगच्चैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यः धारयत्तस्य करस्ता सर्वसिद्धया वज्रमञ्जरणामेदं यो राम कवचं स्मरेत् अव्याहता सर्वत्र लभते जयमङ्गलम् आदिष्टवान्नथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रात प्रबुद्धो बुधकौशिका आरामकल्पवृक्षाणाम् विरामसकलापदाम् अभिराम राम श्रीलोकानां रामश्रीमान्सनप्रभु तरुणौ रूपसम्पन्नौ सुकुमारो महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाञ्जिनाम्बरो फलमुलाशिनो दन्तो तापसौ ब्रह्मचारिणौ पुत्रो दशरथस्यैतो भ्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षकुलहन्तारो त्रायेतां नौ रघुत्तम आतसज्जधनुषा विशुस्पृशा वक्ष्याशुगनिसङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणावक्रतः पथि सदैव गच्छतां सन्नद्धः कवची खड्गी चापबानधरो युवा गच्छन्मनरथोऽस्माकं राम पातु लक्ष्मणः रामो दाशरथी शूरो लक्ष्मणानुचरो बले काकुस्थः पुरुषपूर्ण रघुत्तमा वेदान्तवेदुयज्ञेश पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेयपराक्रमा इत्येतानि जपै नित्यं मद्भक्तश्रद्धयान्विता अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशया रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिर्वे न ते संसारिणे नरहां रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्तं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावनारीं रामाय रामभद्राय रामचन्द्राय राम वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम, राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसास्मरामि श्रीरामचन्द्रचरणो वचसा गृह्णामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्व मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मार्तुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कुजन्तं राम, प्रपद्य। राम, प्रपद्य। राम रामेति मधुरं मधुराक्षरम् शाखां वन्दे वाल्मीकिकोपिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानाम् अर्जनं सुखसम्पदं तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणि सदा विजयते रामं रमेशं भजे रामेनाभियतानिशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलया सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे तत्तुल्यं रामनामवरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु